सरस्याय नमो नाट्याय जमे शक्ताय च नमः पूज्याय च मुख्याय नमो वरिषाय च वरिषाय नमो नेत्याय जमे पूज्याय नमो नित्याय च कव्याय नमो वाक्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ओम हर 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 वस्तुमाय च रुद्राय च नमः ताम्राय च अलमाय च नमः शर्गाय च पशुपतये च नमो उग्राय च देवाय च नमो अग्रे वदाय च दूरे वदाय च नमो अन्ध्रे च अहनीयसे च नमो दक्षेभ्यो अजकेशेभ्यो नमस्काराय नमः शम्भवे भवे च नमः शिवकाय च यस्कराय च नमः शिवाय च हिमकराय च नमः वीर्याय च पूर्याय च नमः वाक्याय च